Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Sita Rama Stotra. This sacred Sita Rama Stotra is a divine composition by Hanumanji, glorifying the divine virtues and love of Bhagwan Ram and Mother Sita. It beautifully encapsulates the divine couple's noble lineage, divine beauty and virtues, illustrating their grace and magnificency. अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवानाम अलङ्कारं वैदेहानाम अलङ्क्रियां रघूनां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवाम् पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं सतानन्दमतानुगां कौशल्यागर्भसम्भूतं वेदीगर्भोदिता स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणाम् चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्द्रनाद्रभुजामध्यं कुङ्कुमाद्रकुचस्थलीं चापालं कृतहस्ताब्जं पद्मालं कृतपाणिकाम् शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कातस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यशक्वस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येशनकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम् अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्थदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामानवाप्नुयात् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीरामा नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीरामा अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीरामा. Let's chant together Hare Krishna Maha Mantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare Hare
Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.